तर्कप्रवेश आंशिकपरीक्षार्थं प्रश्नोत्तराभ्यासः अनुवर्तते। प्रथमः प्रश्नः। विशेषणता विशेष तादात्म्य उभयघटितकार्यकारणभावम् उदाहरत। उत्तरं। कालिकविशेषणतासम्बन्धेन कार्यं प्रति तादात्म्येन कालः कारणम् इति। अत्र काले कार्यकारणयोः समानाधिकरण्यम्। एवं दैशिकविशेषणतासम्बन्धेन कार्यं प्रति तादात्म्येन दिक्कारणम्। अग्रे प्रश्नः। कालिकविशेषणताद्वयघटितकार्यकारणभावम् उदाहरत। कालिकेन कार्यं प्रति अदृष्टं कालिकसम्बन्धेन कारणम् इति। अत्र कार्य अदृष्टयोः कालिकसम्बन्धेन समानाधिकरण्यं काले सम्भवति। अग्रे प्रश्नः। कर्तृत्वतादात्म्य उभयघटितकार्यकारणभावम् उदाहरत। कर्तृतासम्बन्धेन पटं प्रति तादात्म्यसम्बन्धेन कुविन्दः कारणम् इति। अत्र पटकुविन्दयोः कर्तृत्वतादात्म्यसम्बन्धाभ्यां कर्तरि कुविन्दे समानाधिकरण्यं सम्भवति। एवं कुण्डलादिकं प्रति स्वर्णकारस्य कार्यमात्रं प्रति ईश्वरस्य कारणत्वम्। विषयता तादात्म्य उभयघटितं कार्यकारणभावम् उदाहरत। विषयतासम्बन्धेन प्रत्यक्षं प्रति तादात्म्येन विषयः कारणम् इति। अत्र विषये कार्यकारणयोः समानाधिकरण्यम्। एवं विषयितासम्बन्धेन कार्यमात्रं प्रति तादात्म्येन ईश्वरीयं ज्ञानम् इच्छा कृतिश्च कारणम् इति। प्रतियोगिता तादात्म्य उभयघटितकार्यकारणभावम् उदाहरत। प्रतियोगितासम्बन्धेन भवनध्वंसं प्रति तादात्म्येन भवनं कारणम् इति। अत्र प्रतियोगिनि भवनादौ समानाधिकरण्यम्। विषयताद्वयघटितकार्यकारणभावम् उदाहरत। विषयतासम्बन्धेन प्रवृत्तिं प्रति विषयतासम्बन्धेन इच्छा कारणम् इति। अत्र इच्छाप्रवृत्त्योः विषयतासम्बन्धाभ्यां भोजनादौ विषये समानाधिकरण्यम्। एवं विषयतया इच्छां प्रति विषयतया ज्ञानं कारणं, प्रकारतया स्मरणं प्रति प्रकारतया संस्कारः कारणम्। समवायस्वरूप उभयघटितकार्यकारणभावम् उदाहरत। समवायेन पटं प्रति स्वरूपसम्बन्धेन पटप्रागभावः कारणम्। अत्र पटस्य तन्तुषु प्रागभावेन सह समानाधिकरण्यम्। एवं कार्यसामान्यं प्रति प्रागभावः कारणम्। विषयता समवाय उभयघटितकार्यकारणभावम् उदाहरत। द्रव्यनिष्ठविषयतासम्बन्धेन प्रत्यक्षं प्रति समवायेन महत्त्वं कारणम् इति। अत्र द्रव्ये कार्यकारणयोः समानाधिकरण्यम्। एवं अन्येषामपि सम्भवति, यथा स्पार्शनप्रत्यक्षं प्रति उद्भूतस्पर्शः कारणं, चाक्षुषप्रत्यक्षं प्रति उद्भूतरूपं कारणं, चाक्षुषप्रत्यक्षं प्रति आलोकसंयोगः कारणम् इति। लौकिकसन्निकर्षः कतिविधः? लौकिकसन्निकर्षः षड्विधः। संयोगः, संयुक्तसमवायः, संयुक्तसमवेतसमवायः, समवायः, समवेतसमवायः, विशेषविशेषणभावश्चेति। संयोगसन्निकर्षस्य प्रत्यक्षेण साकं त्रीन् कार्यकारणभावान् दर्शयत। संयोगसन्निकर्षस्य प्रत्यक्षेण साकं विशिष्य त्रयः कार्यकारणभावाः भवन्ति। द्रव्यनिष्ठविषयतासम्बन्धेन चाक्षुषप्रत्यक्षं प्रति चक्षुस्संयोगः, स्पार्शनप्रत्यक्षं प्रति त्वक्संयोगः, मानसप्रत्यक्षं प्रति मनस्संयोगः समवायेन कारणम् इति। संयुक्तसमवायसन्निकर्षस्य प्रत्यक्षेण सह कति कार्यकारणभावाः भवन्ति दर्शयत। संयुक्तसमवायसन्निकर्षस्य प्रत्यक्षेण सह विषयता स्वरूप उभयघटिताः पञ्चकार्यकारणभावाः भवन्ति। आद्यो यथा द्रव्यसमवेतनिष्ठविषयतासम्बन्धेन चाक्षुषप्रत्यक्षं प्रति चक्षुस्संयुक्तसमवायः स्वरूपसम्बन्धेन कारणम्। अत्र द्रव्यसमवेतासु गुणक्रियजातिषु समानाधिकरण्यम्। इत्थं द्रव्यसमवेतनिष्ठविषयतासम्बन्धेन स्पार्शनप्रत्यक्षं प्रति स्वरूपसम्बन्धेन त्वक्संयुक्तसमवायः कारणम्, मानसप्रत्यक्षं प्रति मनस्संयुक्तसमवायः कारणम्, घ्राणजप्रत्यक्षं प्रति घ्राणसंयुक्तसमवायः कारणम्, रासनप्रत्यक्षं प्रति रसनासंयुक्तसमवायः कारणम् इति। संयुक्तसमवेतसमवायसन्निकर्षस्य प्रत्यक्षेण सह कति कार्यकारणभावाः भवन्ति दर्शयत।
संयुक्तसमवेतसमवायसन्निकर्षस्य प्रत्यक्षेण सह विषयतास्वरूपसम्बन्धद्वयघटिताः पञ्चकार्यकारणभावाः भवन्ति। तत्र आद्यो यथा द्रव्यसमवेतसमवेतनिष्ठविषयतासम्बन्धेन चाक्षुषप्रत्यक्षं प्रति स्वरूपसम्बन्धेन चक्षुस्संयुक्तसमवेतसमवायः कारणम् इति। अत्र द्रव्यसमवेतसमवेतेषु नीलत्वादिषु सामानाधिकरण्यम्। इत्थं स्पार्शनप्रत्यक्षं प्रति त्वक्संयुक्तसमवेतसमवायः कारणम्। मानसप्रत्यक्षं प्रति मनस्संयुक्तसमवेतसमवायः कारणम्। घ्राणजप्रत्यक्षं प्रति घ्राणसंयुक्तसमवेतसमवायः कारणम्। रासनप्रत्यक्षं प्रति रसनासंयुक्तसमवेतसमवायः कारणम्। समवायसन्निकर्षस्य प्रत्यक्षेण सह कीदृशः कार्यकारणभावः भवति? समवायसन्निकर्षस्य प्रत्यक्षेण सह विषयतास्वरूपसम्बन्धद्वयघटितः एकः कार्यकारणभावः भवति। शब्दनिष्ठविषयतासम्बन्धेन श्रावणप्रत्यक्षं प्रति स्वरूपसम्बन्धेन श्रोत्रसमवायः कारणम् इति। अत्र शब्दे कार्यकारणयोः सामानाधिकरण्यम्। समवेतसमवायसन्निकर्षस्य प्रत्यक्षेण सह कीदृशः कार्यकारणभावः भवति? समवेतसमवायसन्निकर्षस्य प्रत्यक्षेण सह विषयतास्वरूपसम्बन्धद्वयघटितः एकः कार्यकारणभावः भवति। शब्दसमवेतनिष्ठविषयतासम्बन्धेन श्रावणप्रत्यक्षं प्रति स्वरूपसम्बन्धेन श्रोत्रसमवेतसमवायः कारणम् इति। अत्र शब्दसमवेतेषु शब्दत्वादिसामान्येषु सामानाधिकरण्यम्। विशेष्यविशेषणभावसन्निकर्षस्य प्रत्यक्षेण सह कार्यकारणभावान् दर्शयत। विशेष्यविशेषणभावसन्निकर्षस्य प्रत्यक्षेण सह विषयतास्वरूपसम्बन्धद्वयघटिताः बहवः कार्यकारणभावाः भवन्ति। तद्यथा द्रव्याधिकरणक अभावनिष्ठविशेषणतासम्बन्धेन चाक्षुषप्रत्यक्षं प्रति स्वरूपसम्बन्धेन चक्षुस्संयुक्तविशेषणता कारणम्। निर्जनोऽयं प्रदेशः इति चाक्षुषप्रत्यक्षं द्रव्याधिकरणक अभावनिष्ठविशेषणतासम्बन्धेन जनाभावे भवति। तत्र चक्षुस्संयुक्तविशेषणता स्वरूपसम्बन्धेन वर्तते इति सामानाधिकरण्यम्। एवं द्रव्याधिकरणक अभावनिष्ठविशेषणतासम्बन्धेन स्पार्शनप्रत्यक्षं प्रति स्वरूपसम्बन्धेन त्वक्संयुक्तविशेषणता कारणम्। द्रव्याधिकरणक अभावनिष्ठविशेषणतासम्बन्धेन मानसप्रत्यक्षं प्रति स्वरूपसम्बन्धेन मनस्संयुक्तविशेषणता कारणम्। द्रव्याधिकरणक अभावनिष्ठविशेषणतासम्बन्धेन घ्राणजप्रत्यक्षं प्रति स्वरूपसम्बन्धेन घ्राणसंयुक्तविशेषणता कारणम्। द्रव्याधिकरणक अभावनिष्ठविशेषणतासम्बन्धेन रासनप्रत्यक्षं प्रति स्वरूपसम्बन्धेन रसनसंयुक्तविशेषणता कारणम्। चाक्षुषप्रत्यक्षचक्षुस्संयुक्तविशेषणतयोः किं सम्बन्धघटितः कार्यकारणभावः? द्रव्यसमवेत अधिकरणक अभावनिष्ठविशेषणतासम्बन्धेन चाक्षुषप्रत्यक्षं प्रति स्वरूपसम्बन्धेन चक्षुस्संयुक्तसमवेतविशेषणता कारणम्। यथा नीलः श्वैत्याभाववान् इत्यत्र। एवं स्पार्शनादिप्रत्यक्षं प्रति त्वक्संयुक्तसमवेतविशेषणतादिः कारणम्। चाक्षुषप्रत्यक्षचक्षुस्संयुक्तसमवेतसमवेतविशेषणतयोः किं सम्बन्धघटितः कार्यकारणभावः? द्रव्यसमवेतसमवेत अधिकरणक अभावनिष्ठविशेषणतासम्बन्धेन चाक्षुषप्रत्यक्षं प्रति स्वरूपसम्बन्धेन चक्षुस्संयुक्तसमवेतसमवेतविशेषणता कारणम्। यथा रूपगतसामान्यं महत्त्वाभाववत् इत्यत्र। एवं स्पार्शनादिप्रत्यक्षं प्रति त्वक्संयुक्तसमवेतसमवेतविशेषणतादिः कारणम्। चाक्षुषप्रत्यक्षचक्षुस्संयुक्तविशेषणविशेष्यतयोः किं सम्बन्धघटितः कार्यकारणभावः? द्रव्यगत अभावाधिकरणक अभावनिष्ठविशेषतासम्बन्धेन चाक्षुषप्रत्यक्षं प्रति चक्षुस्संयुक्तविशेषणविशेष्यता स्वरूपसम्बन्धेन कारणम्। यथा तेजोभावे रूपं नास्ति इत्यत्र। श्रावणप्रत्यक्षश्रोत्रावच्छिन्नविशेष्यतयोः किं सम्बन्धघटितः कार्यकारणभावः? आकाशाधिकरणक अभावनिष्ठविशेषतासम्बन्धेन श्रावणप्रत्यक्षं प्रति श्रोत्रावच्छिन्नविशेष्यता स्वरूपसम्बन्धेन कारणम्। यथा इह आकाशे शब्दाभावः इत्यत्र।
श्रावणप्रत्यक्षश्रोत्रावच्छिन्नसमवेतविशेष्यतयोः किं सम्बन्धघटितः कार्यकारणभावः। आकाशसमवेत अधिकरणक अभावनिष्ठविशेष्यतासम्बन्धेन श्रावणप्रत्यक्षं प्रति श्रोत्रावच्छिन्नसमवेतविशेष्यता स्वरूपसम्बन्धेन कारणं, यथा इह ककारे गत्वं नास्ति इति प्रत्यक्षम्। श्रावणप्रत्यक्षश्रोत्रावच्छिन्नविशेषणविशेष्यतयोः किं सम्बन्धघटितः कार्यकारणभावः। आकाशगत अभावाधिकरणक अभावनिष्ठविशेष्यतासम्बन्धेन श्रावणप्रत्यक्षं प्रति श्रोत्रावच्छिन्नविशेषणविशेष्यता स्वरूपसम्बन्धेन कारणं, यथा इह शब्दाभावे गत्वं नास्ति इति प्रत्यक्षम्। संयोगसन्निकर्षेण किमिन्द्रियं कस्य प्रत्यक्षं जनयति। चक्षुः त्वक् मनः त्रीणि इन्द्रियाणि संयोगसन्निकर्षेण द्रव्यप्रत्यक्षं जनयन्ति, यथा चक्षुः त्वक् च घटस्य, मनः आत्मनः प्रत्यक्षं जनयति। संयुक्तसमवायसन्निकर्षेण किम् इन्द्रियं कस्य प्रत्यक्षं जनयति। पंच इन्द्रियाणि चक्षुः घ्राणं रसनं त्वक् मनश्च अनेन सन्निकर्षेण गुणानां प्रत्यक्षं जनयन्ति, यथा चक्षुः रूपस्य घ्राणं गन्धस्य प्रत्यक्षं जनयति। संयुक्तसमवेतसमवायसन्निकर्षेण किम् इन्द्रियं कस्य प्रत्यक्षं जनयति। चक्षुरादीनि पंच इन्द्रियाणि अनेन सन्निकर्षेण गुणगतसामान्यानां प्रत्यक्षं जनयन्ति, यथा चक्षुः रूपत्वस्य घ्राणं गन्धत्वस्य प्रत्यक्षं जनयति। समवायसन्निकर्षेण किम् इन्द्रियं कस्य प्रत्यक्षं जनयति। श्रोत्रेन्द्रियम् एकमेव अनेन सन्निकर्षेण शब्दस्य प्रत्यक्षं जनयति। समवेतसमवायसन्निकर्षेण किम् इन्द्रियं कस्य प्रत्यक्षं जनयति। श्रोत्रेन्द्रियम् अनेन सन्निकर्षेण शब्दगतसामान्यस्य प्रत्यक्षं जनयति। द्रव्याधिकरणकस्य अभावस्य प्रत्यक्षं कस्मात् सन्निकर्षात् जायते। द्रव्याधिकरणकस्य अभावस्य प्रत्यक्षं संयुक्तविशेष्यविशेषणभावसन्निकर्षात् जायते। द्रव्यसमवेताधिकरणक अभावानां प्रत्यक्षं कस्मात् सन्निकर्षात् जायते। द्रव्यसमवेत अधिकरणक अभावानां प्रत्यक्षं संयुक्तसमवेतविशेषविशेषणभावसन्निकर्षात् जायते। द्रव्यसमवेतसमवेताधिकरणक अभावानां प्रत्यक्षं कस्मात् सन्निकर्षात् जायते। द्रव्यसमवेतसमवेत अधिकरणक अभावानां प्रत्यक्षं संयुक्तसमवेतसमवेतविशेषविशेषणभावसन्निकर्षात् जायते। अभावाधिकरणक अभावानां प्रत्यक्षं कस्मात् सन्निकर्षात् जायते। अभावाधिकरणक अभावानां प्रत्यक्षं संयुक्तविशेषविशेषणभावसन्निकर्षात् जायते। आकाशाधिकरणक अभावस्य प्रत्यक्षं कस्मात् सन्निकर्षात् जायते। आकाशाधिकरणक अभावस्य प्रत्यक्षम् अवच्छिन्नविशेषतासन्निकर्षात् जायते। आकाशसमवेत अधिकरणक अभावस्य प्रत्यक्षं कस्मात् सन्निकर्षात् जायते। आकाशसमवेत अधिकरणक अभावस्य प्रत्यक्षम् अवच्छिन्नविशेषतासन्निकर्षात् जायते। आकाशगत अभावाधिकरणक अभावस्य प्रत्यक्षं कस्मात् सन्निकर्षात् जायते। आकाशगत अभावाधिकरणक अभावस्य प्रत्यक्षम् अवच्छिन्नविशेषणविशेषतासन्निकर्षात् जायते।